इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। भारतीय जनता पार्टीति दलस्य वरिष्ठः नेता नरेन्द्र मोदी अद्य सायं नैरन्तर्येण तृतीयं वारं प्रधानमंत्री पदस्य शपथ स्वीकरिष्यति। मंत्रिपरिषदः अपि च शपथ ग्रहणम् अद्य। आकाशवाणी दिल्ली राष्ट्रपति भवनात् शपथ ग्रहण समारोहस्य साक्षात् प्रवाचनं सायं पादोन सप्तवादनात् आरभ्य आकाशवाणी सजीव वार्ता वाहिनीषु प्रसारणं भविष्यति। श्री प्रेम सिंह तमांगः श्वः सिक्किम राज्यस्य मुख्यमंत्री पदे शपथ अंगीकरिष्यति। ओडिशायां बुधवासरे भारतीय जनता पार्टीति दलस्य प्रथम मुख्यमंत्रिणः शपथ ग्रहण समारोहस्य सज्जता संचलति। अपि च अद्य आईसीसी 20-20 विश्व चषक प्रतिस्पर्धायां भारत पाकिस्तानयोः मध्ये द्वन्द्वः। अथ वार्ताः विस्तरेण। केन्द्रीय नवीन प्रशासनस्य अद्य भावमानस्य प्रतिज्ञा ग्रहण समारोहस्य सज्जता सम्पन्ना। राष्ट्रपतिः द्रौपदी मुर्मुः एनडीए संसद दलस्य नेतारं नरेन्द्र मोदिनं नवीन प्रशासनस्य निर्माणाय आमन्त्रितवती। शपथ ग्रहण समारोहः अद्य सायं 7:15 राष्ट्रपति भवनस्य प्रांगणे भविता। राष्ट्रपतिः द्रौपदी मुर्मुः श्री नरेन्द्र मोदिनं तस्य मंत्रिपरिषदः सदस्यान् च पदस्य गोपनीयतायाश्च शपथं ज्ञापयिष्यति। श्रीमोदी परह्यः राष्ट्रपतिना सह मेलनं कृत्वा नवीन प्रशासनस्य निर्माणस्य च प्रस्तावं प्रस्तुतवान्। राष्ट्रपति भवनात् बहिः मोदी न्यगदत् यत् राष्ट्रीय जनतांत्रिक गठबंधनम् इति दलं सुदृढं सुस्थिरं विकासोन्मुखं च प्रशासनं निर्माष्यति। श्रीमोदिना उक्तं यत् जनाः राष्ट्रीय जनतांत्रिक गठबंधनम् इत्यस्मै एकं अवसरं दत्तवन्तः। अपि च एतत् 18 लोकसभा नवीनानां यूनां च ऊर्जायाः स्रोतः अस्ति। विदेश मंत्रालयेन सूचितं यत् श्रीलंकायाः राष्ट्रपतिः रानिल विक्रमसिंघे, मालदीवस्य राष्ट्रपतिः डॉक्टर मोहम्मद मुइज़्ज़ू, सेशेलस्य उपराष्ट्रपतिः अहमद अफीफः, बांग्लादेशस्य प्रधानमंत्री शेख हसीना, मॉरिशस देशस्य प्रधानमंत्री प्रवीण कुमार जुगनौथः, नेपालस्य प्रधानमंत्री पुष्प कमल दहलः प्रचंड, भूटानस्य च शेरिंग तोबगे इमे सर्वेपि समारोहे भागं ग्रहीष्यन्ति। एते नेतारः अस्माकं संवाददातृभिः सूचितं यत् श्री मोदिनः अनवरतं तृतीयं वारं प्रधानमंत्री पदस्य शपथ ग्रहण समारोहे भागं ग्रहीतुं निकटवर्तीनां देशानां विभिन्नाः नेतारः आमन्त्रिताः। श्रीमोदी अद्य शपथ ग्रहण पूर्वं स्वदिल्ली आवासे चाय पर चर्चा, चाये पान सहिता चर्चा इति आयोजिता। अस्मिन् भारतीय जनता पार्टी इति दलस्य नेता अमित शाह, जगत प्रकाश नड्डा, डॉक्टर एस जयशंकर, निर्मला सीतारमण, नितिन गडकरी, धर्मेन्द्र प्रधान, पीयूष गोयल, ज्योतिरादित्य सिंधिया, किरेन रिजिजू च सम्मिलिताः आसन्। लोक जनशक्ति पार्टी इति दलस्य राम विलास दलस्य प्रमुखः चिराग पासवानोपि प्रधानमंत्रिणः आवासे अमिलत। आकाशवाणी दिल्ली राष्ट्रपति भवनात् शपथ ग्रहण समारोहस्य साक्षात् प्रवाचनं सायं 5:45 स्वीय FM गोल्ड इन्द्रप्रस्थ तथा अहर्निशम् आकाशवाणी सजीव वार्ता वाहिनीषु प्रसारयिष्यति। आकाशवाणी इत्यस्य यूट्यूब प्रवाहिकायां आकाशवाणी एयर इत्यत्र अपि अस्य कार्यक्रमस्य प्रसारणं यथा समयमेव भविष्यति। अहमदाबाद, बेंगलुरु, चेन्नई, कटक, गुवाहाटी, हैदराबाद, इम्फाल, कोलकाता, मुंबई, तिरुवनंतपुरम आदिषु क्षेत्रेषु राजधानी आकाशवाणी स्थानकानि स्वराज्य संचालनेषु स्वक्षेत्रीय भाषासु प्रवाचनं करिष्यन्ति। यत् राज्यानां एतेषु सर्वेषु प्राथमिक वाहिनीषु स्थानीय रेडियो स्थानकेषु च प्रसारितं भविष्यति।
श्री प्रेम सिंह तमांगः श्वः सायं चतुर्वादने सिक्किमस्य मुख्यमंत्री पदे शपथम् अंगीकरिष्यति। सिक्किम क्रांतिकारी मोर्चा इति दलस्य प्रमुखः श्री तमांगः द्वितीयं वारं मुख्यमंत्री पदे प्रतिज्ञां स्वीकरोति। संप्रत्येव संपन्ने सिक्किम विधानसभा निर्वाचने SKM दलेन द्वात्रिंशदासनेषु एकत्रिंशदासनानि विजितानि। एकम आसनम सिक्किम डेमोक्रेटिक फ्रंट इति दलस्य अंके जातम्। अस्माकं वार्ताहरेण सूचितं यत् SDF प्रमुखः सिक्किम प्रदेशस्य पूर्व मुख्यमंत्री पवन चामलिंगः उभयोः आसनयोः पराजितवान्। प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदं इदानीं आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। ओडिशायां बुधवासरे भारतीय जनता पार्टीति दलस्य प्रथम मुख्यमन्त्रिणः शपथ ग्रहण समारोहस्य सज्जता संचलति। तद्दिने प्रातः भाजपा विधान मंडल दलस्य उपवेशनं भविता। भारतीय ऋतु विज्ञान विभागेन पश्चिमोत्तर भारते अद्यारभ्य उष्ण तरंग प्रवाह संभावितः। विभागेन संसूचितं यत् आगामिषु पंच दिवसेषु मध्य पूर्व भारतस्य उत्तर प्रदेश उत्तर पूर्व मध्य प्रदेश राज्येषु भीषणा उष्णता भविष्यति। ऋतु विज्ञान विभागस्य वैज्ञानिकः डॉक्टर आरके जेनामणिना आकाशवाण्याः वार्ताहराः संसूचिताः यत् आगामिषु त्रिदिवसेषु मध्य महाराष्ट्र सहितं देशस्य दक्षिण क्षेत्रेषु वृष्टिः संभाव्यते। भारतस्य ऋतु विज्ञान विभागेन रत्नागिरि सिंधुदुर्ग सतारा कोल्हापुर मंडलेषु न्यूनात अतिवृष्टेः नारंगवार्णिकी संचेतना प्रसारिता। नासिक अहमद नगरयोः च कृते वज्रपातस्य विद्युद्योतनस्य च नारंगवार्णिकी संचेतनापि प्रसारिता अस्ति। अद्य प्रातः मुंबई नगरस्य उपनगरेषु च अनेकेषु भागेषु निम्न वृष्टिः अभवत्। IMD इत्यनेन मुंबई नगरस्य ठाणे रायगढ़ पालघर सहितानां अन्येषां च विविधानां मण्डलानां कृते पीतवार्णिकी संचेतना ख्यापिता अस्ति। इज़राइल देशः गजापट्टी क्षेत्रस्य नुसीरत स्थले स्वीयान् बंधक भूतान् चतुरः नागरिकान् आतंकीय संघटनस्य कारितवान् हमासस्य निग्रहणात् विमोचनं कारितवान्। इमे नागरिकाः विगते वर्षे अक्टूबर मासस्य सप्तमे दिनांके नोवा संगीत समारोहस्य अवसरे अपहृताः। विमोचिताः बंधकाः उपचाराय चिकित्सालये पंजीकारिताः। तेलुगु देशम दलस्य राष्ट्रीय अध्यक्षः चंद्रबाबू नायडू जून मासस्य द्वादश दिनांके आंध्र प्रदेशस्य मुख्यमंत्री पदस्य शपथं स्वीकरिष्यति। समारोहः विजयवाड़ायां भविता। श्री नायडू चतुर्थं वारं राज्यस्य मुख्यमंत्री भविष्यति। फ्रेंच ओपन टेनिस स्पर्धायाः अंत्यचक्रे अद्य पेरिस इत्यत्र स्पेनस्य कार्लोस अल्काराजस्य द्वंद्वः जर्मन्याः अलेक्जेंडर ज्वेरेवेण भविष्यति। एकविंशति वर्षीयस्य अल्काराजस्य अयम् तृतीया ग्रैंड स्लैम प्रतिस्पर्धा अस्ति। तत्रैव ज्वेरेवः प्रथमं वारं अस्याः प्रतियोगितायाः अंत्यं चक्रं सम्प्राप्नोत्। अद्य ICC 20-20 विश्व चषक प्रतिस्पर्धायां भारत पाकिस्तानयोः मध्ये द्वंद्वो भविष्यति। न्यूयॉर्क नगरस्य नासाउ काउंटी अंतरराष्ट्रीय क्रिकेट क्रीडांगणे द्वितीय समूह अ क्रीडायां भारत दलं प्रतिद्वंद्विनं पाकिस्तान दलं सम्मुखी करिष्यति। अस्य बहुप्रतीक्षितस्य द्वंद्वस्य प्रसारणं भारतीय मानक समयानुसारं सायं 8 वादने भविष्यति। इति वार्ताः।